ओम श्री गणेशाय नमः। अथ श्री लक्ष्मीनारायण स्तोत्रम्। चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिरबिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपर्वतु वः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानंद विधायकाभ्यां भक्तावनानारत दीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीविष्णुकवचस्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु
श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शारङ्भृत् सदा पादौ पातु सरोजाङ्गी अंगे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यानासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषयायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नारायणो यो नरभूजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मंत्राधिदेवो खिलमन्त्रगम्य तमादिनारायण देवमीडे निश्वासभूतान्निगमालिरस्य प्रश्वासरूपागमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संस्कृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणां पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीहरिनाममाला स्तोत्रम् गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं
नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पदमाक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनेकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्याविनाशनं जमदग्निं परं ज्योतिस्तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचरगुरुं देवं तं वन्दे चक्रपाणिनं श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिरशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः चक्रं विद्यावरघटगदा दर्पणं पद्मयुगमं दोर्भिरबिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपर्वतु वः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनानारतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी
नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुरास्यादिविराट्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्रीविष्णुकवचस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शारङ्भृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यानासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषयायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेत् शुद्धः
सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नारायणो यो नरभूजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे। पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे। मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः। मंत्राधिदेवो खिलमन्त्रगम्य तमादिनारायण देवमीडे। निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा। समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे। यस्याष्टवर्णं मनुराजमेकं समाश्रितं संस्कृतिपारमेति। विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे। यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत्। पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे। शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान्। निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे। गुरुर्गुरूणां वृषभो ऋषीणां यों देवदेवः खलु देवतानां। यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे। इति नारायणस्तोत्रं भणितं त्रिपुरारिणां। पठनात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीहरिनाममाला स्तोत्रम्। गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं। नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं। पीताम्बरं पद्मनाभं पदमाक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं। राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं। वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं। दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं। मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं। केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं। भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनेकं भुजङ्गेशं तं वन्दे भवनाशनं। जनार्दनं जगन्नाथं जगज्जाड्याविनाशनं जमदग्निं परं ज्योतिस्तं वन्दे जलशायिनं। चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचर गुरुं देवं तं वन्दे चक्रपाणिनं। श्रियःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं। योगीश्वरं यज्ञपतिं यशोदानन्ददायकं
यमुना जलकल्लोलं तं वन्दे यदुनायकं शालिग्राम शिरशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः चक्रं विद्यावरघटगदा दर्पणं पद्मयुग्मं दोर्भिरबिभ्रत्सुरुचिरतनु मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एके भूतं वपर्वतु वः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानंद विधायकाभ्यां भक्तावनानारत दीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुरास्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघौघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीविष्णुकवचस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शारङ्भृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यानासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषयायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्धः सर्वत्र विजयी भवेत्। श्रीनारायणस्तोत्रम् नारायणो यो नरभूजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मंत्राधिदेवो खिलमन्त्रगम्य तमादिनारायण देवमीडे निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संस्कृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ
तमादिनारायण देवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणां पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीहरिनाममाला स्तोत्रम् गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पदमाक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनेकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्याविनाशनं जमदग्निं परम ज्योतिस् तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचर गुरुं देवं तं वन्दे चक्रपाणिनं श्रीहकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिरशुद्धं शङ्खचक्रोपशोभितं सुरासुरः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघोघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः चक्रं विद्यावरघटगदा दर्पणं पद्मयुगमं दोर्भिरबिभ्रत्सुरुचिरतनु मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्ष्यलक्ष्म्योः एके भूतं वपर्वतु वः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपला वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ
लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत सुखानंद विधायकाभ्यां भक्तावनानारत दीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभाभवपुरधराभ्यां पदमारिशङ्खाब्जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीविष्णुकवचस्तोत्रम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गी अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरू पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्षः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यानासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात्
नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषयायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्योऽवतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं यः पठेत् शुद्धः सर्वत्र विजयी भवेत्। श्रीनारायण स्तोत्र। नारायणो यो नरभूजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायण देवमीडे मंत्रात्मको मंत्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मंत्राधिदेवो खिलमन्त्रगम्य तमादिनारायण देवमीडे निश्वासभूता निगमालिरस्य प्रश्वासरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संस्कृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायण देवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायण देवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणां पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीहरिनाममाला स्तोत्रम् गोविन्दं गोकुलानन्दं गोपालं गोपीवल्लभं गोवर्धनोद्धरं धीरं तं वन्दे गोमतीप्रियं नारायणं निराकारं नरवीरं नरोत्तमं नृसिंहं नागनाथं च तं वन्दे नरकान्तकं पीताम्बरं पद्मनाभं पद्माक्षं पुरुषोत्तमं पवित्रं परमानन्दं तं वन्दे परमेश्वरं राघवं रामचन्द्रं च रावणारिं रमापतिं राजीवलोचनं रामं तं वन्दे रघुनन्दनं वामनं विश्वरूपं च वासुदेवं च विठ्ठलं विश्वेश्वरं विभुं व्यासं तं वन्दे वेदवल्लभं दामोदरं दिव्यसिंहं दयालुं दीननायकं दैत्यारिं देवदेवेशं तं वन्दे देवकीसुतं मुरारिं माधवं मत्स्यं मुकुन्दं मुष्टिमर्दनं मुञ्जकेशं महाबाहुं तं वन्दे मधुसूदनं केशवं कमलाकान्तं कामेशं कौस्तुभप्रियं
कौमोदकीधरं कृष्णं तं वन्दे कौरवान्तकं भूधरं भुवनानन्दं भूतेशं भूतनायकं भावनेकं भुजङ्गेशं तं वन्दे भवनाशनं जनार्दनं जगन्नाथं जगज्जाड्याविनाशनं जमदग्निं परम ज्योतिस्तं वन्दे जलशायिनं चतुर्भुजं चिदानन्दं मल्लचाणूरमर्दनं चराचर गुरुं देवं तं वन्दे चक्रपाणिनं श्रीयःकरं श्रियोनाथं श्रीधरं श्रीवरप्रदं श्रीवत्सलधरं सौम्यं तं वन्दे श्रीसुरेश्वरं योगीश्वरं यज्ञपतिं यशोदानन्ददायकं यमुनाजलकल्लोलं तं वन्दे यदुनायकं शालिग्रामशिरशुद्धं शङ्खचक्रोपशोभितं सुरासुरैः सदा सेव्यं तं वन्दे साधुवल्लभं त्रिविक्रमं तपोमूर्तिं त्रिविधघौघनाशनं त्रिस्थलं तीर्थराजेन्द्रं तं वन्दे तुलसीप्रियम् अनन्तमादिपुरुषम् अच्युतं च वरप्रदम् आनन्दं च सदानन्दं तं वन्दे चाघनाशनं लीलया धृतभूभारं लोकसत्त्वैकवन्दितं लोकेश्वरं च श्रीकान्तं तं वन्दे लक्ष्मणप्रियं हरिं च हरिणाक्षं च हरिनाथं हरप्रियं हलायुधसहायं च तं वन्दे हनुमत्पतिं हरिनाम कृता माला पवित्रा पापनाशिनी बलिराजेन्द्रेण चोक्ता कंठे धार्या प्रयत्नतः।